सावन के पुण्य दिनों में रुद्र सूक्त के मंत्रों के द्वारा भगवान शिव जी का महाभिषेक करना चाहिए। आइए प्रस्तुत करती हैं रुद्र सूक्त के 16 मंत्र। हरि ओम नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यां मुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकशीः। जामिकुङ्गिरिसन्तहस्ते बिभर्ह्यस्तवे। शिवाङ्गिरित्रतां कुरु माहि गुंषीः पुरुखं जगत। शिवेन वचसा त्वा गिरिसाक्षा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखख। अहिष सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव। असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः। सहस्रशो वैखागुंहेडईमहे। असौ जो वसर्पतिनीलग्रीवो विलोहितः। उतैनं गोपा अदृश्रन्नदृश्रन्नुदहर्जः। सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे। अथो जे अस्य शतवानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्ज्याम्मा। जश्च ते हस्त इखवः पराथा भगवो वप। विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत। अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः। जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ज इखुधिस्तवारे असमन्निधेहि तं मा। अवतत्य धनुष्ट्वगुं सहस्राक्षसते खुधे। निशीर्जशल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे। उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मा। मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः। मानो वीरान् रुद्रभामिनो वधिर्हविखमन्तः सदमित्वा हवामहे। हरिः ओम नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यां मुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकशीः। जामिकुङ्गिरिसन्तहस्ते बिभर्ह्यस्तवे। शिवाङ्गिरित्रतां कुरु माहि गुंषीः पुरुखं जगत। शिवेन वचसा त्वा गिरिसाक्षा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखख अहिंस्य सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेडईमहे असौ जो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृश्रन्नदृश्रन्नुदहर्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य शतवानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्ज्याम्मा जश्च ते हस्त इखवः पराथा भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ज इखुधिस्तवारे असमन्निधेहि तं मा अवतत्य धनुष्ट्वगुं सहस्राक्षसते खुधे निसीर्जशल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मा मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोकेतनये मान आयुखिमानो गोखुमानो अस्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधिर्हविखमन्तः सदमित्वा हवामहे। हरिः ॐ मा नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यां मुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकशीः जामिखुङ्गिरिसन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंषीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखख अहिंस्य सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेडईमहे असौ जो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृश्रन्नदृश्रन्नुदहर्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य शतवानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराग्न्योर्ज्याम्मा जश्च ते हस्त इखवः पराथा भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनिसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ज इखुधिस्तवारे असमन्निधेहि तं मा अवतत्य धनुष्ट्वगुंसहस्राक्षसते खुधे निसीर्जशल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मा मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखिमानो गोखुमानो अस्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधिर्हविखमन्तः सदमित्वा हवामहे। हरिः ॐ मा नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यां मुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकशीः जामिकुङ्गिरिसन्तहस्ते बिभर्ह्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंषीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखख अहिष सर्वाञ्जं भयन् सर्वाश्च जातु धान्यो धराचीः परासुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेडईमहे असौ जो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृश्रन्नदृश्रन्नुदहर्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य शतवानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराग्न्योर्ज्याम्मा जश्च ते हस्त इखवः पराथा भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनिसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ज इखुधिस्तवारे असमन्निधेहि तं मा अवतत्य धनुष्ट्वगुंसहस्राक्षसते खुधे निसीर्जशल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे। उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मा मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखि मानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधिर्हविखमन्तः सदमित्वा हवामहे। हरिः ॐ मा नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यां मुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकशीः जामिखुङ्गिरिसन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंषीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखख अहिष्य सर्वाञ्जं भयन् सर्वाश्च जातु धान्यो धराचीः परासुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेडईमहे असौ जो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृश्रन्नदृश्रन्नुदहर्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य शतवानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्ज्याम्मा जाश्च ते हस्त इखवः पराथा भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनिसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ज इखुधिस्तवारे असमन्हि तं मा अवतत्य धनुष्ट्वगुं सहस्राक्षसते खुधे निसीर्जशल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मा मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखि मानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधिर्हविखमन्तः सदमित्वा हवामहे। हरिः ॐ मा नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यां मुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकशीः जामिकुङ्गिरिसन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंषीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखख अहिष सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेडईमहे असौ जो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृश्रन्नदृश्रन्नुदहर्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्ज्याम्मा जश्च ते हस्त इखवः पराथा भगवो वप विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनिसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ज इखुधिस्तवारे असमन्निधेहि तं मा अवतथ्य धनुष्ट्वगुं सहस्राक्षसते खुधे निसीर्जशल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मा मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखिमानो गोखुमानो अस्वेखुरीरिखः मानो वीरान् रुद्रभामिनो वधिर्हविखमन्तः सदमित्वा हवामहे। हरिः ॐ मा नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यां मुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकशीः जामिकुङ्गिरिसन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंषीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखख अहिष सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेडईमहे। असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नदृश्रन्नुदहर्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे। अथो जे अस्य शतवानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्ज्याम्मा जश्च ते हस्त इखवः पराथा भगवो वप। विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः। जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ज इखुधिस्तवारे असमन्निधेहि तं मा। अवतत्य धनुष्ट्वगुं सहस्राक्षसते खुधे। निशीर्जशल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे। उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मा। मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोके तनये मान आयुखि मानो गोखुमानो अश्वेखुरीरिखः। मानो वीरान् रुद्रभामिनो वधिर्हविखमन्तः सदमित्वा हवामहे। हरिः ॐ मा नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यां मुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकशीः। जामिखुङ्गिरिसन्तहस्ते बिभर्ख्यस्तवे। शिवाङ्गिरित्रतां कुरु माहि गुंषीः पुरुखं जगत। शिवेन वचसा त्वा गिरिसाक्षा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखख। अहिष सर्वाञ्जं भयन् सर्वाश्च जातु धान्यो धराचीः परासुव। असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेडईमहे। असौ जो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृश्रन्नदृश्रन्नुदहर्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे। अथो जे अस्य शतवानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्ज्याम्मा जश्च ते हस्त इखवः पराथा भगवो वप। विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः। जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ज इखुधिस्तवारे असमन्हि देहि तं मा अवतत्यधनुष्ट्वगुं सहस्राक्षसते खुधे निसीर्जशल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मा मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोके तनये मान आयुखि मानो गोखुमानो अस्वेखुरीरिखः। मानो वीरान् रुद्रभामिनो वधिर्हविखमन्तः सदमित्वा हवामहे। हरिः ॐ मा नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यां मुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकशीः। जामिखुङ्गिरिसन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंषीः पुरुखं जगत। शिवेन वचसा त्वा गिरिसाक्षा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखख। अहिष सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव। असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेडईमहे। असौ जो वसर्पतिनीलग्रीवो विलोहितः। उतैनङ्गोपा अदृश्रन्नदृश्रन्नुदहर्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे। अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्ज्याम्मा जश्च ते हस्त इखवः पराथा भगवो वप। विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनिसन्नस्य जा इखव आभुरस्य निखङ्गधिः। जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ज इखुधिस्तवारे असमन्हि देहि तं मा अवतत्यधनुष्ट्वगुं सहस्राक्षसते खुधे निसीर्जशल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मा मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोके तनये मान आयुखि मानो गोखुमानो अस्वेखुरीरिखः। मानो वीरान् रुद्रभामिनो वधिर्हविखमन्तः सदमित्वा हवामहे। हरिः ॐ मा नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यां मुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकशीः। जामिकुङ्गिरिसन्तहस्ते बिभर्ह्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंषीः पुरुखं जगत। शिवेन वचसा त्वा गिरिसाक्षा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखख। अहिष सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव। असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेडईमहे। असौ जो वसर्पतिनीलग्रीवो विलोहितः। उतैनं गोपा अदृश्रन्नदृश्रन्नुदहर्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे। अथो जे अस्य शतवानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्ज्याम्मा जाश्च ते हस्त इखवः पराथा भगवो वप। विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत। अनिसन्नस्य जा इखव आभुरस्य निखङ्गधिः। जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ज इखुधिस्तवारे असमन्निधेहि तं मा। अवतत्य धनुष्ट्वगुं सहस्राक्षसते खुधे। निसीर्जशल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे। उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मा। मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः। मानो वीरान् रुद्रभामिनो वधिर्हविखमन्तः सदमित्वा हवामहे। हरिः ॐ मा नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यां मुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकशीः। जामिकुङ्गिरिसन्तहस्ते बिभर्ह्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंषीः पुरुखं जगत। शिवेन वचसा त्वा गिरिसाक्षा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखख। अहिंस्य सर्वाञ्जं भयन् सर्वाश्च जातु धान्यो धराचिः परासुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेडईमहे असौ जो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृश्रन्नदृश्रन्नुदहर्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य शतवानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्ज्याम्मा जश्च ते हस्त इखवः पराथा भगवो वप। विज्यन्धनुः कपर्दिनो विशल्यो बाणवा उत अनिसन्नस्य जा इखव आभुरस्य निखङ्गधिः। जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ज इखुधिस्तवारे असमन्निधेहि तं मा अवतत्य धनुष्ट्वगुं सहस्राक्षसते खुधे। निसीर्जशल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मा मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः। मानो वीरान् रुद्रभामिनो वधिर्हविखमन्तः सदमित्वा हवामहे। ॐ शान्तिः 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 सुशांतिर्भवतु। इन मंत्रों के द्वारा भगवान शाम्ब सदाशिव जी का महाभिषेक करें। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें एवं आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को दबाएं। हर हर महादेव।